अत्र शिष्टागोपाधिकरणे विषयवाक्यम् क्षुते आचामेत् वेदं कृत्वा वेदिं करोति इति स्मृतिः श्रुतिश्च स्मार्तानि आचमनादीनि वर्तन्ते। आचरणमपि पदार्थः एव। आचमनं विना कर्मानुष्ठानं न भवति, परन्तु आचमनं स्मृतिसिद्धम्। क्षुते आचामेत्, क्षुते निष्ठीवने चैव परिधाने अश्रुपातने न तु कर्मस्थ आचामेत् दक्षिणं श्रवणं स्पृशेत् इति वाक्यम्। क्षुते निष्ठीवने, क्षुत नाम क्षुतमिति, क्षुतेरव क्षुते सति क्षुतमिति भाषायां निर्मल तुम्मल इति उच्यते। क्षुतम्। निष्ठीवनं नाम अन्तः वर्तमानस्य बहिः निष्कासनं, वेगेन निष्कासनं क्रियते, तद् निष्ठीवनम्। अन्तः वर्तमानस्य उच्छिष्टस्य बहिः निष्कासनं क्रियते। परिधानं नाम वस्त्रस्य परिधानम्। अश्रुपातनम्, अश्रुपातनं तु स्पष्टम्। एतत् सर्वं भवति चेत् तत्र आचमनं कर्तव्यमित्यस्ति, परन्तु कर्मणि वर्तमानः आचमनं न कुर्यात्। दक्षिणं श्रवणं स्पृशेत्, दक्षिणश्रवणस्य स्पर्शनं कर्तव्यम्। तत्र उच्यते गङ्गाद्याः दक्षिणे कर्णे नासिकाग्रे हुताशनः तावुभौ च समं स्पृष्ट्वा प्रणवेन च शुध्यति इति स्मृतिवाक्यमस्ति। दक्षिणं श्रवणं स्पृशेत् इति। तत्र क्षुत्वा भुक्त्वा रुदित्वा च पुनः इति गौतमधर्मसूत्रं वर्तते। स्मार्तानाम् आचमनादीनां श्रौतैः क्रमकालपरिमाणेनतिभिर्विरोधे श्रौतत्वात् क्रमादीनामेव प्राबल्यात् तद्विषयस्मृतीनाम् अप्रामाण्यम्। तत्र क्षुतादिकं जातम्, तर्हि क्रम कालपरिमाणादिभिर्विरोधः। कथं मध्ये क्षुतं जातम्, आचमनं कर्तव्यं वा? क्रमविरोधः भवति आचमनं क्रियते चेत्। अनन्तरं कालपरिमाणादिविरोधः भवति। अनेन कालविरोधः भवति। पूर्वाह्नकाले इष्टिः कर्तव्या, पूर्वाह्न अतिक्रमः इत्यस्ति। यदि सा पुनः पुनः आचमनं कुर्वन् भवेत् तर्हि कालातिक्रमः भवति, परिमाण अतिक्रमः भवति। तत्र इष्टेः एतावत् परिमाणमित्यस्ति, तत्र आचमनादिकं क्रियते चेत् परिमाणाधिक्योऽपि भवति। अतः श्रौतैः क्रमादिभिर्विरोधे सति श्रौतत्वात् क्रमादीनामेव प्राबल्यात् तद्विषयक आचमनादिविषयक स्मृतीनाम् अप्रामाण्यम्। वेदं कृत्वा वेदिं करोति तस्ति। वेदो नाम सम्मार्जन साधन दर्भमुष्टिः। सम्मार्जनं नाम शोधन, शोधन साधनीभूता दर्भमुष्टिः वेदः। वेदस्य कारणं नाम बंधन अग्रपरिवासनादि संस्कारः। तत्र बंधनं कृत्वा अग्रे तस्य
परिवासना कर्तव्या। तदानीमेव तस्य तादृशरूपं लभ्यते। वेदिर्नाम गार्हपत्य आहवनीयोर्मध्ये चतुरङ्गलङ्घनति इति चतुरङ्गलखाता भूमिः। वेदिं करोति तस्य अर्थः चेत् उद्धन्ति इति शास्त्रमस्ति। एतादृशवाक्यैः विहितः संस्कारः एव वेदीकरणम् इति। तत्र वेदं कृत्वा वेदिं करोति इति श्रुतिबोधितः क्रमः यदि मध्ये आचमनादिकम् अनुष्ठीयते तदा परिपालयितुं न शक्यते। तदेव वदति स्मार्तपदार्थानां बहुत्वात् पूर्वाह्नादिकालः प्रयोगविध्यवगतं परिमाणञ्च न शक्यते अनुग्रहीतुम् इति। तत्र सिद्धान्ती पृच्छति क्रमः यद्यपि श्रुतिसिद्धः तथापि पदार्थधर्मः आचमनं तु पदार्थः। पदार्थापेक्षया पदार्थधर्मः दुर्बलः किल, अतः क्रमः बाधनीयः इति चेत् तत्र पूर्वपक्षे वदति प्रमेय अवगमः प्रमाणपूर्वकः। तत्र प्रथम अवगतत्वात् प्रमाण बलाबलापेक्षया प्रमेय बलाबलं दुर्बलम् इति। तत्र प्रमाण बलाबलं प्रथमतः अवगतम्, प्रमेय बलाबलम् अनन्तरमेव अवगतम्। तर्हि तयोर्मध्ये असञ्जात विरोधित्व न्यायेन प्रमाण बलाबलमेव ग्राह्यम् इति। तत्र पूर्वपक्षः एवम् आसीत् वेदं कृत्वा वेदीं करोति इति श्रुत्या क्रमः बोधितः। आचमनविधिः श्रुते आचरामेरिति स्मार्तः। तत्र यत्र वेदीकरणानन्तरं क्षुतादिनिमित्तकम् आचमनं प्रयुक्तं प्रसक्तं तत्र आचमनं कर्तव्यं वा आचमनकरणेन क्रमः बाधनीयः वा अथवा क्रमः रक्षणीयो वा इति संशये स्मृत्यपेक्षया श्रुतेः प्रबलत्वात् प्रमेय बलाबलापेक्षया प्रथमावगतं प्रमाण बलाबलं प्रबलम् इति हेतुः क्रमः एव रक्षणीयः न मध्ये आचमनं कर्तव्यम् इति। अत्र सिद्धान्तः उच्यते विरोधः एव नास्ति। क्रमं काल परिमाणादेः आचमनादिभिः सह विरोधाभावात् आचमनकरणे न कोऽपि दोषः। कथमिति चेत्
क्रमः पदार्थधर्म पदार्थः प्राप्तश्चेदेव क्रमः प्राप्नोति प्रथमं पदार्थः प्राप्नुवन्ति अनन्तरं तेषां क्रमः ज्ञायते एवञ्च यावत् प्रमाणगम्यानां पदार्थानाम् अविरोधेन क्रमः कल्पनीयः यावत् प्रमाणेषु स्मृतिरपि भवति श्रुतिस्मृत्यादि प्रमाणगम्यानां पदार्थानां प्रथमतः प्राप्तिः तदनन्तरं क्रमः कल्प्यते एवञ्च क्रमादेः उत्तरकालिकस्य न आचमनादिरूपपदार्थविरोधित्वम् परिमाणं विरुध्यते इत्युक्तं पूर्वपक्षिणा यदि मध्ये आचमनं क्रियते तर्हि प्रयोगविधिना अवगतं परिमाणं बाध्यते इति तत्रोच्यते प्रयोगविधिरिति किञ्चित् शास्त्रं नास्ति विधिना अवगतानां पदार्थानां योगपद्यं प्राप्नोति योगपद्यं तावत् अस्माभिः अनुष्ठातुं न शक्यते युगपत् सर्वेषां पदार्थानाम् अनुष्ठानस्य अशक्यत्वात् तदर्थम् अव्यवधानं प्रयोगविधिना उच्यते अव्यवधानं प्रयोगविधिना उच्यते इत्यस्य अर्थः समिधो यजति तनो नपातं यजति इडो यजति बर्हिर्यजति स्वाहाकारं यजति दशपूर्णमासाभ्यां यजेत इति कल्पितः विधीनां सन्निधिरेव प्रयोगविधिः इत्युच्यते न हि तादृशम् एकं वाक्यं नास्ति परिमाणं कस्यापि शास्त्रस्य अर्थः नास्ति परिमाणं न श्रौतम् अतः परिमाणेन विरोधः भवति इति वक्तुं न शक्यते यदि परिमाणेन विरोधः अस्ति इत्युच्यते तदापि आचमनादीनां पदार्थत्वात् प्राबल्यमेव इति प्रथमतः किम् उक्तं विरोध एव नास्ति इत्युक्तं पदार्थप्राप्त्यपेक्षत्वात् क्रमादेः इति पदार्थान् प्राप्नुवन्ति अनन्तरं क्रमः ज्ञायते तत्र आचमनादिकमपि प्राप्तं चेत् को विरोधः क्रमस्य विरोधः अस्ति इति मन्यताम् तदानीमपि स्मार्तम् आचमनं कर्तव्यमेव कुतः पदार्थत्वात् तत्र उच्यते पूर्वपक्षिणा प्रमाणबलाबलं प्रमेयबलाबलापेक्षया प्रबलम् श्रुतिः एकं प्रमाणं स्मृतिः अपरं प्रमाणम् तयोः बलाबलचिन्तायां श्रुतिरेव बलीयसी प्रमेयबलाबलचिन्तायां पदार्थत्वात् आचमनं बलीयः परन्तु प्रथमावगतबलाबलम् आश्रित्य
श्रुतेरेव प्रवृत्त्या क्रम एव अबाधनीयः इति पूर्वपक्षी मन्यते। तत्र उच्यते प्रमाणानां स्वरूपतः विरोधः नास्ति, प्रमेयाणां विरोधेनैव प्रमाणानां विरोधः भवति। यदा प्रमेयविरोधः प्रथमम् आलोच्यते तदानीं प्रमेयबलाबलेन आचमनं कर्तव्यमिति निर्णीते सति प्रमाणबलाबलस्य न प्रवृत्तिः इति आचमनस्मृतिः प्रमाणमेव इति। प्रमाणानां हि अश्वमहिषवत् स्वरूपेण विरोधः नास्ति। विरुद्ध प्रमेय प्रमापकत्वेनैव विरोधः ज्ञायते। प्रमाणस्वरूप आलोचनं प्रथमतः भवति चेदपि प्रमेयस्वरूप आलोचनं विना प्रमाणस्वरूप आलोचनं न भवति इति कृत्वा असंजात विरोधी भवति प्रमेय बलाबलम् इति आचमनादेः बलीयस्त्वम् इति। अत्र संजात विरोधित्वं कथम् आगतम्? असंजात विरोधित्वं तावत् प्रथमतः प्रमेय बलाबलं चिन्त्यते। प्रमेय बलाबल चिंतन अनन्तरमेव प्रमाण बलाबलं चिन्तनीयं भवति। प्रमाणं तावत् प्रथमतः प्रवृत्तं, परन्तु प्रमाणं प्रथमतः प्रवृत्तं प्रमाणाद्धि प्रमेय सिद्धिः, परन्तु प्रमाण प्रवृत्ति काले बलाबल पुनः वदामि प्रमाण स्वरूपं प्रथमतः प्रवृत्तं प्रमाणेनैव हि प्रमेय सिद्धिः, परन्तु बलाबल विषये प्रथमतः प्रमेय बलाबल चिन्तनमेव अनन्तरमेव प्रमाण बलाबल चिन्तनं। कथमिति चेत् इदं प्रमाणं तस्मात् प्रमाणात् प्रबलं वा न वा इति विचारः क्रियते। अस्य प्रमाणस्य तत्प्रमाणापेक्षया दुर्बलत्वं वा प्रबलत्वं वा इति विचारः कदा भवति? प्रमाणयोः विरोधज्ञाने एव भवति। विरोधः यदि न ज्ञायते इदं बलवत् वा इदं दुर्बलं वा इति विचारः एव नास्ति। विरोधज्ञानं कदा भवति? प्रमेययोः विरोधेन भवति। प्रमेयः क्रमः, प्रमेयः आचमनं, तयोः परस्परं योगबद्ध्यं न भवितुमर्हति। क्रमः अनुष्ठीयते चेत् आचमनं न भवति, आचमनं भवति चेत् क्रमो भग्नो भवति। प्रमेययोः विरोधः ज्ञायते। विरोधे ज्ञाते किं प्रबलम्? आचमनं प्रबलं वा क्रमः प्रबलो वा इति विचारः भवति। तद्धेतुनैव प्रमाणयोः बलाबलविचारः भवति। क्रमबोधकं प्रमाणं बलवत् वा आचमनबोधकं प्रमाणं बलवत् वा इति विचारः भवति। तथा च प्रथमतः प्रतीतं प्रमेय बलाबलम् असंजात विरोधी भवति। प्रमेय बलाबल चिन्ताकाले विरोधः कोऽपि न दृश्यते। प्रमेय बलाबल चिन्तानन्तरं प्रमाण बलाबलं चिन्त्यते, तदानीं तु संजात विरोधित्वं। कथम् इति चेत् पूर्वं प्रमेय बलाबलम् अस्माभिः चिन्तितं तद् प्रबलं वा प्रमाण बलाबलं प्रबलं वा इति
तदानीं विचारः भवितुमर्हति। अतः प्रमेयबलाबलम् असञ्जातविरोधि इत्युच्यते। यद्वा अत्र तु वर्णकान्तरं भवति। वार्तिककारस्तु किं कृतवान्, वर्णकान्तरम् अत्र रचितवान्। शाक्यादिग्रन्थेषु वेद अविरुद्धं दानादिकम् उक्तं वर्तते। दानादिवचनस्य बौद्धादि आगमगतस्य प्रमाणत्वम् इति पूर्वपक्षः। तत्र सिद्धान्तः स्वाध्यायोऽध्येतव्यः इति वेदवचनम् वेदोऽखिलो धर्ममूलम् तद्विदाम् च स्मृतिशीले इति गौतमधर्मसूत्रम्। पुराण न्यायमीमांसा धर्मशास्त्राङ्गमिश्रिताः वेदास्थानानि विद्यानाम् धर्मस्य च 14 इति वचनम् मनुस्मृति। अनेन किं भवति, अत्र आदिशब्दः वर्तते। आयुर्वेदो धनुर्वेदः गान्धर्वं चेति तत्त्रयम् अर्थशास्त्रं चतुर्थं तु विद्या हि 18 तु इति। एतैः वचनैः नियतप्रमाणप्रतिपाद्यानामेव धर्मत्वप्रमिति इत्यादि वचनैः नियतप्रमाणप्रतिपाद्यानामेव धर्मत्वं प्रमितं वर्तते। अन्यतः बौद्धादि आगमात् प्रमितस्य फलसाधनत्वं नास्ति इति तेषां बौद्धाद्यागमानाम् अप्रामाण्यमेव इत्युक्तम्। अहिंसा परमो धर्मः इति बौद्धागमः वर्तते। तत्र अहिंसादिः शिष्टैः परिगृह्यते। अयं परिग्रहः वेदमूलकः न शाक्यादिवचनमूलकः। शाक्यादिग्रन्थस्य प्रामाण्यं शिष्टैः न स्वीकृतम्। एवञ्च शाक्यादिवचनेन अनुष्ठीयमानं श्रेयस्साधनं न भवति इत्युच्यते। तत्र स्मर्यते च पुराणेषु धर्मविप्रीति हेतुषु खलु शाक्यादयः तेषां को वाक्यं श्रोतुमर्हति इति वार्तिककारः वदति। एवञ्च शाक्यादि वचनम् अप्रमाणमेव इति वर्णकान्तरमत्र उक्तमस्ति। एवमेव अस्मिन् शिष्टारोपाधिकरणे आचारस्य आत्मतुष्टेश्च प्रामाण्यं साधितम्। कथमिति चेत् वसन्तोत्सवादयः आचाराः वर्तन्ते। तेषाम् आचाराणां प्रामाण्यमस्ति वा? तथैव भोजनव्यतिरेकेण जलं न पास्येत् इति श्रुतिस्मृति अविरुद्ध संकल्प
विषय शिष्ट आत्मतुष्टिः वर्तते। तस्याः प्रामाण्यं वर्तते वा इति पृष्ट्वा तत्र साधितमस्ति श्रुतिस्मृतिः सदाचारः स्वस्य इयत्प्रियमात्मनः सम्यक् संकल्पजः कामः धर्ममूलमिदं जगत् यस्मिन् देशे य आचारः पारम्पर्यक्रमागतः श्रुतिस्मृत्यविरोधेन सदाचारः उच्यते। एवम् आचारश्चैव साधूनाम् आत्मनस्तुष्टिरेव हि इति धर्मशास्त्रवचनात् शिष्टाचारस्य प्रामाण्यं स्वीक्रियते। आत्मतुष्टेरपि प्रामाण्यं स्वीक्रियते। अत एव असंशयं क्षत्रपरिग्रह क्षमा यदार्यमस्याम् अभिलाषि मे मनः सतां हि सन्देहपदेषु वस्तुषु प्रमाणमन्तःकरणप्रवृत्तयः इति कालिदासवचनमपि सङ्गच्छते इति वदन्ति। परन्तु शिष्टैः धर्मबुद्ध्या अनुष्ठीयमानाः आचाराः एव प्रमाणम्। आत्मतुष्टिरपि तादृश्येव प्रमाणम्। वार्तिकारेण उक्तं कस्यचित् जायते तुष्टिः अशुभेऽपि इह कर्मणि। कस्यचित् जायते तुष्टिः अशुभेऽपि इह कर्मणि। शाक्यस्य वा कुहेतूक्तिः वेद ब्राह्मण दूषणे पशुहिंसादि संबद्ध यज्ञे तुष्यन्ति हि द्विजाः तेभ्येव तु यज्ञेभ्यः शाक्याः क्रुध्यन्ति पीडिताः। तत्र वेद ब्राह्मण दूषणे शाक्यस्य कुहेतु उक्तिः वर्तते। पशुहिंसादि संबद्ध यज्ञे द्विजाः तुष्यन्ति तेभ्यः एव यज्ञेभ्यः शाक्याः क्रुध्यन्ति पीडिताः। क्रुधगृहेष्यासूयार्थानां यं प्रति कोपः इति सूत्रेण चतुर्थी विभक्ति भवति। शूद्रान्नभोजनेनापि तुष्यन्ति अन्ये द्विजातयः। स्वमातुलसुतां प्राप्य दाक्षिणात्यश्च तुष्यति। अन्ये तु सव्यलीकेन चेतसा तत् न कुर्वते इति। मातुलसुता परिणयादिकं दाक्षिणात्यैः क्रियमाणमपि प्रमाणं न भवति इति वार्तिकारः वदति। तत्परम् आचारप्रामाण्याधिकरणम्। अत्र वसन्तोत्सवादीनाम् अनिबद्धानाम् प्रामाण्यम् अस्ति वा इति विचारः कृतः। तत्र इदं वर्णकान्तरमिति केचित् चतुर्थम् अधिकरणम् इदम् इति अपरे विषयः पूर्वमेव उक्तः। वसन्तोत्सवः होलाकोत्सवः इत्येतादृशाः उत्सवाः तत्तद्देशीयैः अनुष्ठीयन्ते। तेषां प्रामाण्यमस्ति वा न वा इति चेत् तत्र पूर्वपक्षी मन्यते
वेदमूलकत्वम् एतेषाम् यद्यस्ति तर्हि अष्टकाः कार्याः इति यथा स्मृतिकारैः अष्टकादि कृत्यानां निबन्धनं कृतं तथा एतेषां निबन्धनम् अकरिष्यत परन्तु निबन्धनं तु नास्ति कुत्रापि ग्रन्थे वसन्तोत्सवादिकं न निबद्धम् तद्विदाञ्च स्मृतिशीले इति गौतमसूत्रमस्ति किल इति चेत् तद्विदां वेदविदां स्मृतिः शीलञ्च प्रमाणम् इति किल अर्थः इति चेत् तथा अस्ति परन्तु निबन्धनं तैः कृतमस्ति विशेषतः अनिबन्धनेन तेषां श्रुतिदर्शनाभावनिश्चयः भवति ते तावत् आचारादिकं निबध्नन्ति निबन्धनक्षमाः अपि ते विशेषरूपेण एतेषां निबन्धनं न कुर्वन्ति नाम तद्विदाञ्च स्मृतिशीले इति सामान्यतः उक्तवन्तः स्मृतिकाराः विशेषरूपेण वसन्तोत्सवः कर्तव्यः कोलाकोत्सवः कर्तव्यः इति तैः निबन्धः न कृतः अतः एतेषां स्मृतिकाराणाम् एतन्मूलभूत श्रुतिदर्शनं नास्ति इति निश्चिनुमः अतः अप्रमाणम् एते आचाराः इति पूर्वपक्षः तत्र सिद्धान्तः यदि निबन्धनं क्रियते तर्हि तत् स्मृतौ अन्तर्भूतः भवति किल शीलमेव न भवति तथैव उच्यते तद्विदाञ्च स्मृतिशीले इत्यत्र पूर्वपक्षी एवं मन्यते सामान्यतः तेषाम् आचारः प्रमाणम् इत्युच्यते सामान्यतः तेषाम् आचारः प्रमाणम् चेदपि विशेषरूपेण निबन्धनं तैः न कृतम् स्मृतिः प्रमाणम् इत्युक्तवन्तः स्मृतिकाराः वेद अनुक्तम् वेदे अनुष्टम् पदार्थं स्मृतौ निबध्नन्ति तद्वत् विशेषरूपेण आचारान् अपि ते अत्र प्रदर्शयेयुः इति पूर्वपक्षः तत्र समाधानम् उच्यते धर्मबुद्ध्या वैदिके अनुष्ठीयमानत्वात् स्मृतिवदेव वैदिकत्वम् धर्मबुद्ध्या अनुष्ठीयमानत्वात् शिष्टैः तत्र स्मृतेः प्रामाण्यं कथं स्वीक्रियते शिष्टपरिग्रहादेव स्मृतेः प्रामाण्यं न शाक्यस्मृतेः शाक्यवाक्यस्य तद्वत् शिष्टपरिग्रहात् प्रामाण्यं विशेषतः निबन्धनं नास्ति किल इति चेत् गौरवभियामदोषः तत्र गौरवं भवतीति भीत्या तैः विशेषतः निबन्धनं न कृतम् परन्तु दृष्टो धर्मव्यतिक्रमः साहसञ्च महताम् इति गौतमधर्मसूत्रम् अनन्तरमेव धर्मव्यतिक्रमः साहसञ्च भवति धर्मव्यतिक्रमः नाम विश्वामित्रः स्वमांसं भुक्तवान् धर्मव्यतिक्रमः साहसमपि भवति तत्र धर्म उल्लङ्घनमपि कुत्रचित् दृष्टमस्ति कथमिति चेत् वसिष्ठः आत्महत्यार्थं समुद्रं गतवान् तद् साहसम् आत्महत्या तु न कर्तव्या येन कृतं तत् प्रयत्नः कृतः साहसम् सहसा
तेन आत्महत्यार्थं प्रयत्नः कृतः। तत्कथं सङ्गच्छते इति चेत् तत्सर्वं धर्मबुद्ध्या अनुष्ठीयमानं न, अतः न वैदिकम्। एतावता विश्वामित्रवसिष्ठादीनां शिष्टानां कार्यं सर्वमपि अवैदिकम् इति वक्तुं शक्नुमः। अतः आचाराणामपि धर्माधर्मयोः प्रामाण्यम् अस्त्येव। अत्र अन्येपि आचाराः स्वीकर्तुं शक्यन्ते। इदानीं तिरुमलक्षेत्रे जनाः आगत्य तत्र केशां ददति। तस्य मूलभूत श्रुतिः स्मृतिर्वा नास्ति। अनन्तरं कन्यामासे पृष्ठे दीपज्वालनं कुर्वन्ति, शिष्टाः अपि कुर्वन्ति शनिवासरे। इदं सर्वम् आचारत्वेनैव प्रमाणम्, अन्यथा प्रामाण्यं वक्तुं न शक्यते इति वदन्ति।